स्तोत्र श्री श्रीशङ्करावतारयं खण्डराज महामते तस्मै महालसेशाय मणिमङ्गलारये नमः ऋषिणायस्तपसिद्ध्या अवतीर्य महीतले दनाशयस्तस्मै मणिमल्लारये नमः यो वेदमयमास्थाय महाश्वमपराजितं जङ्गे दैत्यन्तिकुन्तस्मै मणिमल्लारये नमः पीतवस्त्रपरिधाणा पीताभरणभूषिता त्रैलोक्यवन्तितस्तस्मै मणिमल्लारये नमः मार्गशीर्षे महामासे प्रत्यप्तं यन्महोत्सवः यो वीष्टदो विभुंस्तस्मै मणिमल्लारये नमः देवाप्रतापमार्तण्ड्रभैरवाशत्रुवृन्दणा सर्वापत्तिहरस्तस्मै मणिमल्लारये नमः खण्डराजप्रसीद त्वं सर्वापत्तिमपाकुरु पाहि मां त्वं प्रभो प्रभोतुभ्यं मणिमल्लारये नमः कायिनमनसा वाचा येऽपराधा मया कृता तां प्रभो प्रभोतुभ्यं मणिमल्लारये नमः कन्नडराजस्तुतिमिमं त्रिसन्ध्यं यः पटेर्विजा सर्वं कामांसप्लेह शिवलोके महीयते